शिवशक्त्या युक्तो यदि भवति शक्तप्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरी कथमपि सहस्रेण शिरसां हरसं शुद्ध्यैनं भजति भासितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जटानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति वदन्यपाणिभ्यामभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि शरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् सरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्त प्रभवति हि मोहाय महताम् धनुपौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्त सामन्तो मलय मरुता योधनरथ तथाप्येक सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात् लगा जगदितमनङ्गो विजयते कनत्काञ्चीधामा करिकलभकुम्भस्तननथा परीक्षीण मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि ददाना करतले